ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 16 श्लोका 4। अन्वाचरन् अन्वाचरन् उपदिशन् अपि उपदिशन् अपि अन्वाचरन्नुपदिशन्नपि अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं मोक्षधर्मम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मम् त्वं भ्रातृमान् बदरिकाश्रमम् अध्यवात्सीः बदरिकाश्रमम् अध्यवात्सीः बदरिकाश्रममध्यवात्सीः बदरिकाश्रममध्यवात्सीः त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः। शक्रः अथ शक्रोथ शक्रोथ ते शमतपः बलनिस्सह आत्मा ते शमतपः बलनिस्सह आत्मा ते शमतपोबलनिस्सहात्मा ते शमतपोबलनिस्सहात्मा शक्रोथ ते शमतपोबलनिस्सहात्मा शक्रोथ ते शमतपोबलनिस्सहात्मा। दिव्याङ्गना परिवृतं दिव्याङ्गना परिवृतं दिव्याङ्गना परिवृतं प्रजिघाय मारं प्रजिघाय मारं दिव्याङ्गना परिवृतं प्रजिघाय मारं दिव्याङ्गना परिवृतं प्रजिघाय मारं शक्रोथ ते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघाय मारं शक्रोथ ते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघाय मारम्। अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः शक्रोथ ते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघाय मारं शक्रोथ ते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघाय मारम्। अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः शक्रोथ ते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघाय मारम्। अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः शक्रोथ ते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघाय मारम्। अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः शक्रोथ ते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघाय मारम्। अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः शक्रोथ ते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघाय मारम्।